Naraniam chapter 98. यस्मिन्नेतद्विभातं यत इदमभवत् येन चेदं य एतत् द्योस्मादुत्तीर्णरूप खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्रा नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते जन्माथो कर्मणां स्फुटमिह गुणदोषादिकं वा न यस्मिन् लोकानामूतये य स्वयम् अनुभजते तानि मायानुसारी बिभ्रच्शक्तिररूपोऽपि च बहुतररूपो विभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। नो तिर्यञ्चं न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टं यत्स्यानिषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छेर्नावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैः अपि सकलजगत् स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कमठैव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्य रूपा धत्ते यासौ अविद्या गुणफणिमतिव द्विष्वदृश्यावभासं विद्यात्वं सैव याता श्रुतिवचनलवैर्यत्कृपास्यन्दलाभे संसारारण्यसद्य स्त्रुटनपरशुताम् एति तस्मै नमस्ते। भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्य द्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधे तिमिरलयविदौ जीर्णरज्जोश्च यद्वत् द्विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। यद्भीत्योतेदि सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीता पद्मजाद्याः पुनरुचितबलिनाहरन्तेऽनु कालं येनैवारोपिता प्राङ्निजपदमपि ते चावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कूर्म प्रमाणम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रीशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमम् आक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहम् अनिशं योगभेदैर्भजे त्वाम् सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीह निर्द्वन्द्वं निर्विकारं निखिलगुणगण व्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहि मोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशम्
दुर्वारं द्वादशारं त्रिशतपरिमिलत् षष्टिपर्वाभिवीतं सम्भ्राम्यत् क्रूरवेगं क्षणमनुजगदच्छादिद्य सन्ध्याविमानं चक्रं ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् नारायण अखिलगुरो भगवन् नमस्ते।